सर्वेषां पुनरपि स्वागतं। बनारस हिंदू विश्वविद्यालयेन प्रचाल्यमाने अस्मिन् स्वयमित्याख्ये पाठ्यक्रमे सर्वेषां पुनरपि हार्दं स्वागतं। यथा वयम् इतः पूर्वं परमलघुमञ्जूषायाः विहङ्गवीक्षणम् इत्याख्यं पाठं वयम् अत्र पठामः। तत्र आदौ शक्तिविचारप्रसङ्गे अस्माभिः विचारः प्रस्तुतः आसीत्। तत्र वृत्तिः त्रिधा, शक्तिः, लक्षणा, व्यञ्जना इति। तत्र शक्तेः स्वरूपम् उक्त्वा ततः लक्षणायाः अपि स्वरूपम् अस्माभिः प्रावाचि। लक्षणायाः भेदः कीदृशः, कति प्रकारिका इयं लक्षणा भवति, एवञ्च लक्षणायाः निमित्तानि कानि भवन्ति, तास्थ्यात् ताद्धर्म्यात् इत्यादीनि निमित्तानि अपि अस्माभिः उक्तानि। इतः परं लक्षणाविषये विभिन्नदार्शनिकानां मतम् अत्र उद्धृत्य लक्षणायाः बीजं किमस्ति, लक्षणावृत्तिस्वीकारे एकस्य शब्दस्य अथवा एकस्य वाक्यस्य एकैव अर्थः स्यात् खलु, पुनः अपरार्थः अंगीकारे किं बीजं स्यात्, अपरवृत्ति अंगीकारे किं कारणं स्यात् इति चेत् लक्षणायाः किं बीजं, लक्षणायाः किं कारणं, लक्षणावृत्तिस्वीकारे किं कारणम् इति विषये किञ्चित् अद्य मीमांसकानां कः अभिप्रायः, तत्र नैयायिकाः किम् अभिप्रयन्ति, वैयाकरणाश्च किम् अभिप्रयन्ति इति विषये किञ्चित् अद्य पश्यामः। अग्रे पुनः वेदान्तिनः अपि जहदजहत् लक्षणाविषयेपि किञ्चित् अभिप्रयन्ति। तदपि किञ्चित् पाठ्यक्रमानुसारं पाठ्यांशानुसारं किञ्चित् तत्रापि प्रविशामः। अद्य लक्षणाविचारस्य द्वितीयोऽयं पाठः। तत्र लक्षणाप्रसङ्गे दार्शनिकानां के अभिप्रायाः सन्ति, कानि मतानि सन्ति इति अद्य मुख्यः विचारणीयः अंशः। प्रधानेषु विषयेषु अद्य वयं लक्षणाविषये मीमांसकाः किम् अभिप्रयन्ति, लक्षणायाः बीजविषये नागेशस्य अभिप्रायः कः, तत्र नैयायिकाः किम् अभिप्रयन्ति, तत्र लक्षणायाः अंगीकारे अन्वयानुपपत्तिः अपेक्षते वा, तात्पर्यानुपपत्तिः अपेक्षते वा, कतरः पक्षः ज्यायान् इति अयमपि अंशः अद्य अस्माभिः विचार्यते। जहत् अजहत् लक्षणाविषये वेदान्तिनाम् अभिप्रायः कः, तत्र तत्त्वमसि इत्यत्र कथं वाक्यार्थबोधः जायते इति एतान् सर्वान् विषयान् समाकलय्य अद्य किञ्चित् वयं विचारं प्रतुष्टुषामः। आदौ लक्षणायाः बीजविषये, लक्षणावृत्ति अंगीकारे किं बीजं, किं प्रयोजनं, किं कारणम् इति चेत् तत्र मीमांसकाः इत्थम् अभिप्रयन्ति, अन्वयानुपपत्तिप्रतिसन्धानञ्च लक्षणाबीजम् इति। नाम यदा द्वयोः पदयोः अन्वयः न संभवति, शक्त्या उपस्थापितयोः पदयोः अन्वयः यदा न भवति, तदानीम् अपरा इयं वृत्तिः जागर्ति, सेयं वृत्तिः लक्षणावृत्तिः इति उच्यते। एवं च अन्वयानुपपत्ति प्रतिसन्धानञ्च लक्षणायाः बीजम् इति। यत्र अन्वयः परस्परपदयोः अन्वयः न संभवति, तदानीं लक्षणावृत्तिः जागर्ति, लक्षणया च अर्थः परिकल्प्य तदानीम् अन्वयानुपपत्तिः विधीयते इति अयं प्रकारः मीमांसकानां। यथा गंगायां घोषः इति प्रसिद्धे अस्मिन् वाक्ये लक्षणा अंगीकारे कथम् अन्वयानुपपत्ति प्रतिसन्धानं ज्ञानं भवति, लक्षणायाः बीजं भवति इति विषये किञ्चित् विचारयामः। तत्र गंगायाः घोषः इत्यत्र गंगापदेन प्रवाहरूपः अर्थः उपस्थाप्यते, घोषः इति पदेन च आभीरपल्ली इति अर्थः उपस्थाप्यते। एवं च जलप्रवाहे आभीरपल्ल्याः अधिकरणत्वस्य
अन्वयः न सम्भवति। यतोहि जलप्रवाहे कश्चन ग्रामः आभिरपल्ली, कश्चन आभिरपल्लीविशेषः ग्रामः स्थातुं न शक्नोति। एवं च आधारत्वस्य अयोग्यत्वात्, जलप्रवाहे आभिरपल्ल्याः आधारत्वस्य अयोग्यत्वात् द्वयोः अन्वयः न सम्भवति। एवं च अन्वयः यदा न सम्भवति वाक्यार्थबोधः न जायते। यदा वाक्यार्थबोधः न जायते तदानीं पदेन उपस्थापितः यः अर्थः, शक्यः यः अर्थः, सः संबंधिनं स्मरति। स च संबंधी तदानीम् अपरं कञ्चनम् अर्थम् उपस्थापयति। यथा अत्र गङ्गायां घोष इत्यत्र गङ्गापदेन यदा जलप्रवाह इति अर्थः उपस्थाप्यते, जलप्रवाहे आभिरपल्लीनामकः ग्रामविशेषः, स्थलविशेषो वा यदा स्थातुं नार्हति, योग्यता न सम्भवति, तदानीं वाक्यार्थबोधः न जायते, अन्वयः अनयोः पदयोः न जायते इति कृत्वा गङ्गापदेन स्वशक्यसम्बन्धं स्मरते। शक्यसम्बन्धेन च गङ्गापदेन स्वशक्यसम्बन्धिज्ञानं, तीरार्थरूपं यद् ज्ञानं तद् ज्ञानं तत्र उपतिष्ठते। एवं च गङ्गापदस्य घोषपदेन यदा अन्वयः न सम्भवति तदानीं गङ्गा इति पदम् उपस्थापितः यः, गङ्गा इति पदेन उपस्थापितः यः अर्थः, सः अर्थः यदा नान्वेति घोष इति पदेन सह, तदानीं सः अन्यं कञ्चनम् अर्थं तत्र उपस्थापयते। गङ्गापदेन तीर इति अर्थः लक्ष्यते। इत्थञ्च अन्वयानुपपत्तिः न सम्भवति इति कृत्वा अन्वयानुपपत्तिसम्पादनाय तत्र गङ्गापदेन तावत् तीरार्थः लक्ष्यते। तीरार्थे लक्षिते तीरे इति अर्थे इदानीं तीरे आभिरपल्ली घोषः इति अन्वयो सम्भवति इति कृत्वा इदानीं वाक्यार्थबोधः जायते। एवं च आदौ शक्त्या पदमुपतिष्ठते, पदेन अर्थः उपतिष्ठते, अर्थेन अन्वयबाधो भवति, अन्वयबाधात् पुनः वाक्यार्थबोधो न जायते। तदानीं वाक्यार्थबोधाभावेन तावत् सम्बन्धस्य उपस्थितिः भवति, सम्बन्धेन सम्बन्धिपदस्य उपस्थितिः भवति, तेन उभयोः पदयोः अन्वयः सम्भवति इति कृत्वा इत्थं लक्षणाविषये अन्वयानुपपत्तिप्रतिसन्धानञ्च लक्षणायाः बीजम् इति मीमांसकाः अनुभवन्ति। तदुक्तं ग्रन्थकारेण मूले एव अन्वयानुपपत्तिप्रतिसन्धानञ्च लक्षणायाः बीजम् इति। अन्वयानुपपत्तिप्रतिसन्धानं नाम अन्वयस्य वाक्ये शक्यार्थ उपयुक्ततायाः अनुपपत्तिः असङ्गतिः, तस्याः प्रतिसन्धानं विचारः इति अन्वयानुपपत्तिप्रतिसन्धानमिति पदस्य अर्थः। अर्थात् द्वयोः उपस्थापितयोः अर्थयोः यदा परस्परः अन्वयः न सम्भवति तदानीं तेन असङ्गतिः जायते इति कृत्वा असङ्गत्या उपस्थापितेन अर्थेन अन्यस्य अर्थस्य प्रतिसन्धानं भवति। तदानीं तत् प्रतिसन्धानेन यः अर्थः उपतिष्ठते तेन अर्थेन अन्वयानुपपत्तिः भवति, तदानीं वाक्यार्थबोधः जायते इति अयं प्रकारः मीमांसकानां। लक्षणायाः तदाख्यद्वितीयवृत्तेर्बीजं मूलं ज्ञापकम्। अतः अन्वयानुपपत्त्या एव द्वितीयेयं वृत्तिः लक्षणावृत्तिः अङ्गीक्रियते इति मीमांसकाः अभिप्रयन्ते। यदा वाक्ये शक्यार्थो हि नान्वयं लभते तदैव लक्षणाविषय उदेति इति आशयः तेषाम्। वस्तुतस्तु अस्मिन् प्रसङ्गे नागेशः अथवा अन्ये नव्याः नैयायिकाः किञ्चित् भिन्नमेव मतम् उपस्थापयन्ति। वदन्ति ते वस्तुतस्तु तात्पर्यानुपपत्तिप्रतिसन्धानमेव लक्षणायाः बीजम् इति। नाम तात्पर्या न केवलम् अन्वयानुपपत्तिप्रतिसन्धानमेव लक्षणायाः बीजम्, अपि तु वक्तुः यः आशयः, सः आशयः यदा द्वाभ्यां पदाभ्यां नोपतिष्ठते तदानीं लक्षणाबीजं
जागर्ति, लक्षणा जागर्ति इति, लक्षणावृत्तिः जागर्ति इत्यर्थः। अतः तात्पर्यानुपपत्तिप्रतिसन्धानमेव लक्षणायाः बीजम् इति वैयाकरणाः नव्यनैयायिकाश्च इत्थम् आमनन्ति। तात्पर्यं नाम किं नाम वक्तुः आशयः, वक्ता किं वक्तुम् इच्छति, वक्ता किं विवक्षति, तं विवक्षार्थम् आश्रित्य एव लक्षणावृत्तिः जागर्ति इति। यथा अन्यथा यदि केवलम् अन्वयानुपपत्तिप्रतिसन्धानमेव लक्षणायाः बीजम् इति अङ्गीक्रियेत, तदानीं गङ्गायां घोषः इत्यत्र घोषपदे यदि लक्षणया मकरः इति अर्थः उपस्थाप्यते, तदानीं गङ्गायां घोषपदेन मकरः इत्यर्थः उपस्थाप्यते, तदानीं गङ्गायां मकरः इति अर्थः अन्वयः सम्भवत्येव। तावता अन्वयानुपपत्तिः सम्भवत्येव। एवं च घोषपदे मकरादि अर्थः उपस्थापनेन अन्वयः सम्भवति इति कृत्वा तत्र लक्षणा एवं लक्षणा भवति इति वक्तुं शक्यते। परन्तु वक्तुः आशयः सः न, सः घोषपदेन मकरं न उपस्थापयितुम् इच्छति, अपि तु घोषनाम आभीरपल्ली, कश्चन ग्रामविशेषः, कश्चन वसतिविशेषः। तत्र गङ्गा इति पदेन कथं तर्हि आभीरपल्ल्याः उपवेशः तत्र भवति इति चेत् तदानीं गङ्गापदेन तावत् वक्ता यद् वक्तुमिच्छति, नाम गङ्गातीरे अयं ग्रामविशेषः अस्ति इति, नदीविशेषः, ग्रामविशेषः, स्थानविशेषः अस्ति, ग्रामविशेषः अस्ति इति वक्तुः आशयः। अतः गङ्गापदेन तावत् तीरार्थः लक्ष्यते, स च तीरार्थः तात्पर्यानुपपत्त्या एव सम्भवति इति कृत्वा तात्पर्यानुपपत्तिप्रतिसन्धानमेव लक्षणायाः बीजम् इति उच्यते। नो चेत् केवलम् अन्वयानुपपत्तिप्रतिसन्धानम् इति यदि बीजं लक्षणायाः स्यात्, तदानीं घोषपदे मकरादि अर्थः यदि उपस्थाप्यते तदानीमपि अन्वयः सम्भवति। परन्तु यः वाक्यार्थबोधः वक्तुः अपेक्षते स वाक्यार्थबोधः न जायेत। तस्मात् न केवलम् अन्वयानुपपत्तिः प्रतिसन्धानमेव लक्षणायाः बीजम्, अपि तु वक्तुः यः आशयः स आशयः तात्पर्यपदेन उच्यते। एवं तत् तात्पर्यानुपपत्तिप्रतिसन्धानमेव लक्षणायाः बीजम् इति नागेशः अभिप्रैति। किञ्च नव्यनैयायिकाः अपि तथैव तात्पर्यानुपपत्तिप्रतिसन्धानमेव लक्षणायाः बीजम् इति आमनन्ति। तदेव मूले ग्रन्थे उच्यते। अन्यथा गङ्गायां घोष इत्यादौ घोषादिपदे एव मकरादिलक्षणापत्तिः तावतापि अन्वयानुपपत्तिपरिहारात्। एवं च घोषपदेन यदि लक्षणया मकरः इति अर्थः उपस्थाप्यते तावता अन्वयः सम्भवत्येव। परन्तु वक्तुः यः आशयः सः अर्थः तत्र तेन वाक्येन न भवति इति कृत्वा तात्पर्यानुपपत्तिप्रतिसन्धानमेव लक्षणायाः बीजम् इति वक्तव्यम्। गङ्गायां घोष इत्यत्र गङ्गापदस्य प्रवाहरूपार्थस्य घोषपदे अन्वय अनुपपत्तौ घोषपदे एव मकरार्थे लक्षणा सम्भवति। यदि हि अन्वयानुपपत्तिरेव लक्षणा बीजत्वेन गृह्यते चेत्, यतो हि घोषपदे मकरलक्षणायामपि अन्वय उपपत्तिर्भवत्येव, प्रवाहेपि मकरसम्भवात् इति। एवं तत्र टीकादिषु घोषपदेन मकरादि इति अर्थलक्षणया उपस्थाप्य अन्वयानुपपत्तिः साधयितुं शक्यते इति कृत्वा तथा अभिप्रयन्ति टीकाकाराः। किन्तु तेन यत् प्रयोजनमादाय लक्षणा समुपास्यते सत्यपि वाचके शब्दे तेन तन्न संसूचितं भवति। अर्थात् वक्ता यद्वक्तुमिच्छति, गङ्गायां घोषः इति वाक्येन वक्ता यद्वक्तुमिच्छति सः अर्थः मकरादि अर्थे लक्षिते तथा अर्थः नोपतिष्ठते। अतः लक्षणया मकरादि अर्थः उपस्थाप्यते चेदपि अन्वयानुपपत्तिस्तु भवत्येव, परन्तु वक्तुः आशयः तत्र न सम्भवति इति कृत्वा तत्र वक्तुः इच्छा एव वक्तुः कथनस्य यः अभिप्रायः तस्य अभिप्रायस्य प्रतिसन्धानमेव लक्षणायाः बीजम् इति वक्तव्यम्। अन्यदपि उदाहरणं तत्र उपस्थाप्यते।
मूले एव गंगायां पापी गच्छति। इदानीं गंगायां पापी गच्छति इति चेत् अन्वयानुपपत्तिप्रतिसन्धानमेव लक्षणायाः बीजम् इति अङ्गीकारे पापिपदेन गंगापदेन तावत् लक्षणया नरकः इति अर्थः यदि उपस्थाप्यते, यान् नरके पापी गच्छति इति अर्थः सम्भवति, अन्वयानुपपत्तिः सम्भवत्येव। एवं च गंगापदेन लक्षणया नरकः इति अर्थः उपस्थाप्यते, तावता अन्वयानुपपत्तिः सम्भवत्येव। एवं परन्तु वक्तुः आशयः सा न। वक्तुः आशयः तत्र गंगायां पापी गच्छति नाम पापी नाम पूर्वजन्म कृतं यत् पापं तादृश पापवान् पापम् आचरितवतः अत्र स्मरणं भवति। एवं च गंगायां पापी गच्छति नाम जन्मनि यत् पापं तेन विहितं तादृशः पापवान् अयं पापी गच्छति। किमर्थं गच्छति नाम गंगा नदी नद्यां स्नानेन तस्य पापं क्षीयते। एवं च पापीपदेन पूर्वजन्मकृत पापविशेषः तत्र लक्ष्यते पापीपदेन। अन्यथा यदि केवलम् अन्वयानुपपत्तिः एव अन्वयानुपपत्तिप्रतिसन्धानं लक्षणायाः बीजं स्यात्, तदानीं गंगापदे तावत् लक्षणया नरकः इति अर्थः उपस्थाप्य अन्वयानुपपत्ति साधयितुं शक्येत स्म, परन्तु तथा आशयः वक्तुः नास्ति। अतः अत्र पापी इति पदे तावत् पूर्वजन्मकृतं पापं लक्षणया उपस्थाप्य तं पापम् अत्र तस्मात् पापात् विमोक्तुम् अत्र गंगा नदी स्नानार्थम् अयं गच्छति इति अर्थः वक्तुः आशयः। तदेव मूले उच्यते गंगायां पापी गच्छति इत्यादौ गंगापदस्य नरके लक्षणापत्तेश्च। गंगायां पापी गच्छति इत्यत्र पूर्वपक्षमात्रग्रहणे तु नाम यदि केवलम् अन्वयानुपपत्तिप्रतिसन्धानं लक्षणायाः बीजम् इति अत्र पूर्वपक्षपदेन स एव अर्थः उपस्थाप्यते। एवं च गंगायां पापी गच्छति इत्यत्र पूर्वपक्षमात्रग्रहणे तु गंगापदे नरकलक्षणा स्यात्, तावतापि अन्वयोपपत्तेः। एवं तावतापि अन्वयः सम्भवत्येव। तात्पर्यग्रहणे तु वस्तुतः तात्पर्यं तु वक्तुः आशयस्तु स न। तात्पर्यग्रहणे तु पापीपदस्य पूर्वोपात्तपापे जने लक्षणया न तथा पत्तिः। एवं च अत्र तात्पर्यं किम् अस्ति इत्युक्ते वक्तुः आशयः कः अस्ति इत्युक्ते पूर्वजन्मनि यत् पापं तेन विहितं तादृशः पापवान् अयम्, अथवा पूर्वस्मिन् काले यत् पापं तेन विहितं तादृशः पापवान् अयं गंगायां गच्छति नाम गंगा नदीं प्रति गच्छति। किमर्थम् इत्युक्ते स्नानाय, येन तस्य पुण्योदयो भवति इति विश्वासेन सह गच्छति इति वक्तुः आशयः। एवं च यदि केवलम् अन्वयानुपपत्तिः इति उच्यते तदानीं गंगापदे नरक लक्षणया नरक इति अर्थः उपस्थाप्य तदापि अन्वयानुपपत्ति साधयितुं शक्यते। तेन अव्यवस्था भवति। किञ्च वक्तुः यः आशयः, वक्तुः यत् तात्पर्यं तन्न सम्भवति इति कृत्वा अन्वयानुपपत्तिप्रतिसन्धानं न लक्षणायाः बीजम् अपि तु तात्पर्यानुपपत्तिप्रतिसन्धानमेव लक्षणायाः बीजम् इति नव्यनैयायिकाः किञ्च नागेशादयः नव्यवैयाकरणाः अपि तथैव मन्यन्ते। तदेव वदति अस्माकं तु भूतपूर्वपापावच्छिन्ने लक्षकत्वे तात्पर्यात् न दोषः। अस्माकं नाम वैयाकरणानां नैयायिकानां नये तावत् पापीपदेन भूतपूर्वपापावच्छिन्न अयं पुरुषः तत्रैव लक्षणा, पापीपदेन लक्षणाया सह एव अर्थः उपस्थाप्यते। किञ्च अपरमपि एकम् उदाहरणं तत्र ग्रन्थे उपस्थाप्यते। नक्षत्रं दृष्ट्वा वाचं विसृजेत् इति। इदानीं नक्षत्रं दृष्ट्वा वाचं विसृजेत् इत्यत्र अन्वयः सम्भवति एव। यदा नक्षत्रं पश्यति, दिवाकालेपि क्वचित् नक्षत्राणि भवन्ति एव कदाचित्। एवं च नक्षत्रं यदा पश्यति तदानीं सः वाचं विसृजेत्, अर्थात् मौनी भवति, मौनेन तिष्ठति इति अर्थः। एवं च अनेन वाक्येन अन्वयानुपपत्तिः नास्ति, अन्वयः भवत्येव। एवं च तत्र लक्षणायाः आवश्यकता नास्ति, परन्तु ग्रन्थकृद्भिः तत्र लक्षणा अङ्गीकृता। लक्षणा अङ्गीकारे किं बीजं नाम तात्पर्यानुपपत्तिः प्रतिसन्धानमेव बीजम्। एवं च अत्र तात्पर्यानुपपत्तिप्रतिसन्धानेन तावत् लक्षणया तावदत्र नक्षत्रपदेन नक्षत्रयुक्तः कालः नाम रात्रिः। एवं च रात्रौ
वाचं विसृजेत्। रात्रिकाले तावत् मौनेन स्थातव्यं, शब्दं न कुर्यात् शब्दं न कुर्यात् इति अर्थः। एवं च नक्षत्रपदेन लक्षणया नक्षत्रयुक्तः यः कालः रात्रिविशेषः सः अत्र उपस्थाप्यते। यदि अन्वयानुपपत्तिप्रतिसन्धानमेव लक्षणायाः बीजं स्यात् तदानीम् अत्र अन्वयानुपपत्तिः सम्भवति इति कृत्वा लक्षणाङ्गीकारस्य आवश्यकता न स्यात्, परन्तु ग्रन्थकृद्भिः अत्र लक्षणा स्वीकृता। तत्र कथं चेत् अत्र वक्तुः आशयः रात्रौ वाचं विसृजेत् इति, रात्रौ न वदेत्, रात्रौ मौनी भवेत् इत्यर्थः। स च अर्थः कथम् आगच्छति इत्युक्ते नक्षत्र इति पदेन तात्पर्यानुपपत्तिप्रतिसन्धानेन तत्र नक्षत्रपदेन नक्षत्रयुक्तः यः कालः रात्रिः स कालः अत्र उपतिष्ठते। तदेव मूले उच्यते नक्षत्रं दृष्ट्वा वाचं विसृजेत् इत्यत्र अन्वयसम्भवेऽपि मूले एव पंक्तिः इत्थमस्ति। नक्षत्रं दृष्ट्वा वाचं विसृजेत् इत्यत्र अन्वयसम्भवेऽपि तात्पर्यानुपपत्त्येव लक्षणा स्वीकारात्। नक्षत्र दृष्ट्वा वाचं विसृजेत् इत्यत्र यदा कदा दिवापि नक्षत्रदर्शनसम्भवात् अन्वयलाभेऽपि तेन रात्रौ इति यत् तात्पर्यं तस्य अलाभेन एव तत्र लक्षणा अंगीक्रियते। सा च लक्षणा कथम् अंगीक्रियते नाम वक्तुः आशयम् आश्रित्य, तात्पर्यम् आश्रित्य तत्र लक्षणा आश्रियते। एवं च तात्पर्यानुपपत्तिप्रतिसन्धानमेव लक्षणायाः बीजम् इति फलतः समागच्छते। इदानीम् अपरत्र क्वचित् केषुचित् उदाहरणेषु अन्वयानुपपत्त्यापि लक्षणा उपतिष्ठते इति दार्शनिकैः उपस्थाप्यन्ते उदाहरणानि। तर्हि अस्तु नाम तात्पर्यानुपपत्तिप्रतिसन्धानं लक्षणायाः बीजं भवतु नाम, परन्तु अन्वयानुपपत्तिप्रतिसन्धानमपि लक्षणायाः बीजम् इति तेषाम् आशयः। वस्तुतः द्वयोः बीजत्वस्वीकारे गौरवदोषात्, एकस्य बीजत्वस्वीकारे अर्थे लाभे पुनः द्वयोः कारणत्वाङ्गीकारे मानाभावः किञ्च गौरवापत्तिः इति तत्किञ्चित् अत्र वयं विचारयामः। एकानुगमकस्वीकारेण तत्र मूले तावत् एवमस्ति, एकानुगमकस्वीकारेण निर्वाहे अनेकानुगमस्वीकारे गौरवाच्च अन्वयानुपपत्तिप्रतिसन्धानञ्च लक्षणायाः बीजमिति केचित् वदन्ति। यथा आयुर्वै घृतं यजमानः प्रस्तर, अत्र आयुर्वै घृतं नाम अत्र आयुः एव घृतं नाम घृतभोजनेन आयुः वर्धते। एवं च घृतपदेन तावत् आयुः लक्ष्यते इति। इत्यादौ न हि तात्पर्यानुपपत्तिः अपितु अन्वयानुपपत्तिः। अत्र तात्पर्यानुपपत्तिः नापेक्षते, केवलम् अन्वयानुपपत्त्या एव लक्षणा आयुः पदेन घृतम् अथवा घृतपदेन आयुषः उपस्थितिः भवति। एवं च अत्र तात्पर्यानुपपत्तिप्रतिसन्धानं प्रति न गन्तव्यम्, अन्वयानुपपत्तिप्रतिसन्धानेनैव लक्षणा उपतिष्ठते इति केचित् अभिप्रियन्ते। तेन अन्वयतात्पर्य अन्यतर अनुपपत्तिरिहि लक्षणाबीजत्वेन स्वीकार्या इति तेषां पक्षः। नाम क्वचित् अन्वयानुपपत्तिप्रतिसन्धानेन लक्षणा जागर्ति, क्वचित् तात्पर्यानुपपत्तिप्रतिसन्धानेन लक्षणा जागर्ति। एवं च इत्थं वक्तव्यम् अन्वय तात्पर्य अन्यतर अनुपपत्तिर्हि लक्षणाबीजत्वेन स्वीकार्या इति तेषाम् आशयः। तत्र तात्पर्यानुपपत्तिरूपैक अनुगमकस्वीकारेणेव निर्वाहः सम्भवात् अनेकानुगमकस्वीकारे गौरवाच्च तात्पर्यानुपपत्तिरेव लक्षणाबीजत्वेन ग्राह्या इति ग्रन्थकृदाशयः। प्रकृतग्रन्थकारः नागेशः वदति, वस्तुतः केवलं तात्पर्यानुपपत्तिप्रतिसन्धानेनैव यदा एकेन अनुगमकेन लक्षणा सिद्ध्यति तर्हि अपरस्य अनुगमकस्य स्वीकारे गौरवापत्तिः। एकमेव कारणं यदि एकेनैव कारणेन यदि लक्षणावृत्तिः जागर्ति तर्हि कारणान्तरं स्वीकारे गौरवापत्तिः इति। एवं च लक्षणाबीजस्वीकारे न अन्वयानुपपत्तिप्रतिसन्धानं लक्षणायाः बीजं स्यात् अपितु तात्पर्यानुपपत्तिप्रतिसन्धानमेव लक्षणायाः बीजम्। क्वचित् जहत् अजहत् लक्षणा विषये वेदान्तिनः प्रयन्ति, यत्र विशिष्टार्थबोधक शब्दः
तत्र कस्यचित् अंशस्य त्यागः, कस्यचित् अंशस्य परिग्रहः इति, एवं च एकत्र त्यागः एकत्र ग्रहणम् इति जहत् अजहत् लक्षणा इति तृतीयमपि भेदं समर्थयन्ति वेदान्तिनः। यथा इदानीं ग्रामो दग्धः पटो दग्धः इति चेत् ग्रामः इति शालासमुदाय विशेषं किञ्चित् पदं। तत्र शालासमुदाये क्वचित् समुदाये काश्चन शालाः यदि दग्धाश्चेदपि अयं ग्रामः, एकस्मिन् ग्रामे कानिचन गृहाणि दग्धानि चेत् किमुच्यते अस्माभिः? स ग्रामः एव दग्धः, स ग्राम एव भस्मसात् जातः इति उच्यते। वस्तुतः सर्वाणि गृहाणि न भस्मसात् जातानि, तथापि यत्र यानि गृहाणि भस्मसात् जातानि तत्र तानि गृहाणि आश्रित्य सम्पूर्णस्य ग्रामस्य दाहविषये जनाः वदन्ति। एवं च समुदायविशिष्टे अर्थे क्वचित् यत्र दाहः तत्र तु सम्भवति, यत्र दाहः नास्ति तत्रापि अयं दग्धः इति लक्षणया भवति इति। एवं जहत् अजहत् लक्षणा इति पटो दग्धः इति उच्यते। पटो नाम तन्तुसमवायः एव। तत्र वस्त्रस्य एकः अंशः दग्धश्चेदपि अयं पटः दग्धः इति उच्यते। एवं च दग्धविषये तु चिन्ता नास्ति। अदग्धस्यापि दग्धत्वं कथम् इति चेत् तत्र जहत् अजहत् इति एकत्र त्यागः एकत्र च परिग्रहः इति, एवं जहत् अजहत् लक्षणा इति तृतीयमपि भेदं समर्थयन्ति लक्षणायाः। तथैव तत्त्वमसि इत्यत्र तत्पदेन तावत् ब्रह्मणः परामर्शः भवति, नाम सर्वज्ञत्वविशिष्टचैतन्यं। त्वं पदेन तावत् अल्पज्ञत्वविशिष्टचैतन्यम्। इदानीं द्वयोः तत्त्व अनयोः अभेदान्वयबोधः भवति, परन्तु तत्र सर्वज्ञत्व अल्पज्ञत्वयोः भेदत्वात् तत्र कथम् अभेदबोधः स्यात् इति चेत् तत्र तत्पदेन सर्वज्ञत्वविशिष्टं यत् चैतन्यं, त्वं पदेन अल्पज्ञत्वविशिष्टं यत् चैतन्यं, तत्र तत्पदेन सर्वज्ञत्वस्य त्यागः, त्वं पदेन अल्पज्ञत्वस्य त्यागः। एवं च तत्रापि चैतन्यम् अवशिष्यते, अत्रापि चैतन्यम् अवशिष्यते। एवं च द्वयोः चैतन्ययोः तावत् अभेदबोधः भवति। एवं च एकस्य अंशस्य त्यागः जातः, सर्वज्ञत्व अंशस्य त्यागः, अल्पज्ञत्वस्य अंशस्य त्यागः, चैतन्यस्य परिग्रहः। एवं च एकस्मिन् पदे एकस्य भागस्य त्यागः, अपरस्य भागस्य ग्रहणम् इति जहत् अजहत् इति जहत् अजहत् लक्षणा इति अभिप्रयन्ति वेदान्तिनः। तत्र एवं च अयमपि कश्चन भेदलक्षणायाः इति तेषाम् आशयः। वस्तुतः लक्षणायाः अयं भेदः नास्ति इति वैयाकरणाः अङ्गीकुर्वन्ति। वैयाकरणाः वदन्ति, तत्र उच्यते महाभाष्यकृदपि समुदायेषु प्रवृत्ताः शब्दाः अवयवेष्वपि वर्तन्ते इति नैतादृशस्थले लक्षणा अनुमन्यते। वस्तुतः समुदायस्थले यत् पदम् उद्दिष्टं तत्पदम् अवयवविशेषेपि लौकिकव्यवहारे प्रयुज्यते एव। एवं च तदर्थं लक्षणावृत्ति अङ्गीकारस्य अपेक्षा नास्ति, अपि तु तत्र शक्त्या एव अवबोधः भवति, अतः पृथक् तदर्थं लक्षणा नाङ्गीकार्या इति जहत् अजहत् लक्षणाविषये यद् तृतीयं भेदम् उपस्थापयन्ति वेदान्तिनः, तत्र ग्रन्थकारस्य अथवा महाभाष्यकाराणामपि तत्र नैर्भर्यं नास्ति इति कृत्वा अयं भेदः लक्षणायाः नास्ति इति अभिप्रयन्ति। इत्थञ्च अस्मिन् पाठे तावत् वयं लक्षणायाः बीजविषये मीमांसकानां कः अभिप्रायः, तत्र नव्यनयायिकाः नव्यवैयाकरणाः प्रकृतग्रन्थकारः नागेशः किम् अभिप्रयति इति अत्र वयं विचारं कृतवन्तः। तत्र अन्वयानुपपत्तिप्रतिसन्धानं न लक्षणायाः बीजम्, अपि तु तात्पर्यानुपपत्तिप्रतिसन्धानमेव लक्षणायाः बीजं स्यात्। अन्यथा गङ्गायां पापी गच्छति इत्यादिषु गङ्गापदेन नरकपदस्यापि उपस्थितिः स्यात् लक्षणया।
तेन वक्तुः आशयः न सिद्ध्यति, तात्पर्यं न सिद्ध्यति इति कृत्वा अन्वयानुपपत्तिप्रतिसन्धानं न लक्षणायाः बीजं। किञ्च गङ्गायां घोष इति प्रसिद्धे अस्मिन् वाक्येपि घोषपदेन यदि लक्षणया मकरः इति अर्थः उपस्थाप्यते तावतापि अन्वयः सम्भवति, परन्तु वक्तुः यः आशयः स आशयः अत्र नोपतिष्ठते इति कृत्वा वस्तुतः अत्र लक्षणायाः बीजविषये अन्वयानुपपत्तिप्रतिसन्धानं लक्षणायाः बीजम् अपि तु तात्पर्यानुपपत्तिप्रतिसन्धानमेव लक्षणायाः बीजम् इति आपाततः अस्मिन् पाठ्यांशे अस्मिन् भागे लक्षणायाः अस्मिन् भागे वयं अयं विषयः उपस्थापितवन्तः। अग्रे पुनः लक्षणायाः भेदविषये लक्षणायाः तत्र मीमांसकः यथा पदे लक्षणा स्वीक्रियते तथा मीमांसके वाक्येपि लक्षणाम् अङ्गीकुर्वन्ति, तत् कथमिति अग्रिमे पाठे वयं पश्यामः। एतावता अत्रैव समापयामः। धन्यवादः।